एतस्य समागतः धृतराष्ट्रस्य दुर्बुद्धे युद्धे प्रियचिकित्सकः संजय उवाच एवमुक्तो ऋषिकेशो गुराकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्म द्रोण प्रमुखात् सर्वे च महिष्ठिताम् उवाच पार्थपश्येतान् समवेतान् कुरुनिति तत्र पश्चात्स्थितान् पार्थ पितरनाथ पितामहान् आचार्यान् मातुलान् भर्तॄन् पुत्रान् पौत्रान् सखींस्तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य कौन्तेयः सर्वान् बन्धून् अवस्थितान् कृपया परयाविष्टो निशीजन्मब्रवीत् अर्जुन उवाच कृष्ण युयुत्सुं समवस्थितान् शीघ्रमेवमवक्त्राणि मोहनं च परिशुष्यति वेपथुश्च शरीरे मे रोमहर्षस्य जायते गण्डीवं संसदे हस्त्वा त्वच्चैव परिदह्यते न च शक्नं न पश्चातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयान् पश्यामि हत्वा सदनमाहवे न कांस्ये विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नु राज्यं भोगा सुखानि च तमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्या पितरः पुत्रा तथैव च पितामहा मातुला श्वशुरा पुत्रा शैला सम्बन्धिनस्तथा एतन्न हन्तुमिच्छामि भ्रातोऽपि मधुसूदन अपि त्रैलोक्यराजस्य हेतो किनु महि कृते निहत्य धृतराष्ट्रान्नः का प्रीतिः जनार्दन पापमेवाश्रयेदस्मान् हत्वैतानाततायिनः तस्मान्नर्हा वयं हन्तुं धृतराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यपि ते न पश्यन्ति